सर्वेभ्यः संस्कृतानुरागिभ्यः साहित्यविद्यावधू प्रणयिजनेभ्यश्च सादरं नमः। अर्वाचीन संस्कृतमिति नाम्ना सुविदितायाः त्रैमासिक संस्कृतपत्रिकायाः नवीनः अङ्कः समुपलब्धः। स चायमङ्कः ऐषमः एप्रिल मासस्य 15 दिनाङ्कादारभ्य जुलाई मासस्य 15 दिनाङ्कं यावत् इति यः अवधिर्वर्तते तत्कृते प्रकाश्यतामेति अयं सप्तचत्वारिंशत्तमे वर्षे पत्रिकायाः द्वितीयस्तृतीयश्च अङ्कः वर्तते। संयुक्ताङ्कोऽयं खलु वर्तते। अनेन पत्रिकायाः षडशीत्युत्तरशततमं षडशीत्युत्तरशततमः अङ्कः प्रकाश्यतां गतः इति। प्रायशः 200 अङ्काः अस्य पत्रिकायाः सद्य एव पूरिताः स्युः। अङ्कम् इदं दर्शं पत्रिकायाः नवीनामिमां सञ्चिकां च विलोक्य परितोषनिर्भरं चित्तं जातम्। इयं पत्रिका विंशशतकस्य मूर्धन्यविदुषः प्रकृष्टसंस्कृतमहाकवेः सुरसरस्वत्याः समुपासकस्य आचार्यवर्यस्य रमाकान्तशुक्लस्य मानसपुत्री वर्तते। तैः इयं सुचिरं लालिता परिपोषिता बहूनि वर्षाणि किशोरीव इयं स्वकीयैः नर्मालापैः क्वचिद् हास्यैः क्वचिद् विलासैः रसिकजनानां चेतांसि रञ्जयति स्म। अनन्तरं च क्वचिद् युवतीव शृङ्गारपूर्णानि काव्यानि प्राकाश्यं नीतवती। क्वचिच्च अर्वाचीन संस्कृतसाहित्यस्य कामपि काष्ठां प्रकटीकृतवती। सम्प्रति तेषां विपश्चिदपश्चिमानां सुकवीनां रमाकान्तशुक्लवर्याणां महाप्रयाणानन्तरं तेषां सुशिष्यैः ऋषिराजपाठकवर्यैः इयं सम्पाद्यते। तेषां प्रधानसम्पादकत्वे पत्रिकेयं सम्यक् प्रचलति इति महतः हर्षस्य खलु अयं विषयः। ऋषिराजपाठकः अस्य प्रधानसम्पादकः। विद्वन्मणिर्वर्तते, सङ्गीतनिपुणो वर्तते, सामवेदाचार्यः, शुक्लयजुर्वेदाचार्योऽयं वर्तते, विद्यावाचस्पतिर्वर्तते। अनतिसाधारणनैपुणीं प्रदर्शयति अयं पत्रिकायाः सातत्यनिर्वहणे। संयुक्तसम्पादकः खलु पत्रिकायाः अभिनवशुक्लः वर्तते। तेषामेव रमाकान्तशुक्लवर्याणां सुयोग्यः पुत्रः। प्रबन्धसम्पादकश्च तेषामेव द्वितीयः पुत्रः आनन्दवर्धनशुक्लः वर्तते। एते सर्वे जनाः संस्कृतविद्यानुरागिणः सन्ति। महत्कार्यम् एते सम्पादयन्ति। एते त्रयोऽपि सर्वथा अभिनन्दनीयाः। पत्रिकायाः एतस्मिन् अङ्के ऋषिराजपाठकस्य सुचिन्तितं विचाररमणीयं हृद्यं निर्वद्यं सम्पादकीयं वर्तते। राजकुमारमिश्रः सुकविर्वर्तते। तस्य शारदास्तवः इति काव्यं। तथैव वसन्तकुमारभट्टस्य अष्टमूर्तिशिवस्य स्तुतिः। अरविन्दकुमारतिवारीवर्यस्य महाकुम्भो विजयताम् इति ललितगद्यविरचितं, क्वचित् क्वचित् पद्यैः खचितं, चम्पूशैल्यां विरचितं
काव्यं वर्तते। असारे खलु संसारे इति मनतोषभट्टाचार्यस्य काव्यम् अत्र सुगुम्फितं वर्तते। महाभारत पर्वसूची स्तोत्रमिति स्तुतिकाव्यं श्रुतिकानेटकरवर्यायाः वर्तते। सुरेन्द्रगुरुस्तवः सोमवीरसिंहलस्य तथैव विरहाग्नौ रङ्गस्मृतिः इति दण्डपाणेः आचार्यस्य अत्र वर्तते। त्वत्कृते इति ललितं काव्यं महेशशास्त्रिणः तथैव युवराजदीपककुमार भोगांवकरस्य काव्यद्वयम् अत्र योजितं वर्तते। कुशाग्र अनिकेतः कुशाग्रो निकेतः सम्प्रति संस्कृतविद्वत्सु कामपि काष्ठाम् आरोहति। स्वकीयेन पाण्डित्येन प्रत्यग्रवैदुष्येन यन्त्रादिसहायैः तत्र अत्यन्तमेव सन्दर्भसामग्री संवलितान् लेखान् अयं सम्पादयति। पाश्चात्यपण्डितप्रणीताः कालिदासप्रशस्तयः इति अस्य लेखः अत्र प्रकाशितः वर्तते। यद्यपि आदौ आचार्यवर्याणां वैराघवाणां वी राघवन् महोदयानां पाश्चात्य संस्कृतपण्डितानां संस्कृतपद्यानि इति शीर्षकेण लेखः पूर्वं प्रकाशितः। तदनन्तरम् आङ्ग्लभाषायां सत्यव्रतशास्त्रिणा पुस्तकं प्रणीतं। तत्रापि पाश्चात्यविदुषां पद्यानि इति विषयमेव आदाय तेषां पुस्तकं वर्तते। मयापि अत्र पाश्चात्यविदुषां बहूनि पद्यानि सङ्कलितानि, पत्राण्यपि तेषां सन्ति। क्वचित् एच् विल्सन् महोदयानां, क्वचित् च अन्येषां विदुषाम् आचार्यवर्यैः गयाचरणत्रिपाठिभिः सुभाषितशतकं यवनशतकम् इति काव्यद्वयं शर्मण्यदेशविदुषा प्रणीतं, प्रकाशितं, सम्पाद्य सम्यक् सम्पाद्य इति नैकैः विद्वद्भिः अस्यां दिशि प्रारम्भिकं कार्यं कृतम्। अनेन तत् कार्यं कामपि परिणतिं प्रापितं कुशाग्रेण अनिकेतेन। एवं कुशाग्रबुद्धिः वर्तते। अनिकेतोऽपि विद्यानिकेते अयं विलसति। महेशचन्द्र शर्मा गौतमः उपन्यासकारः गद्यकारः सुप्रथितः वर्तते। वैयाकरणनैपुणी अस्य सुविदिता वर्तते। प्राप्ते क्षणे ध्रुवं रत्नं कर्दमेऽपि महीयते इति एतस्य काव्यं वर्तते। तथैव इलाघोषवर्यायाः प्रतीक्षा इति कविता वर्तते। रीता त्रिवेदीवर्यायाः अपि पलाशपुष्पमधिकृत्य मुक्तककाव्यम् अत्र मनोरञ्जयति। विशिष्य ऋषिराजजानीवर्यस्य अस्माकं कालस्य कश्चन अनुपमः यः कविर्वर्तते, तस्य चतुरङ्गक्रीडेति काव्यं, चतुरङ्गक्रीडेति अभिनवगीतम् अत्र वर्तते। अत्र चतुरङ्गक्रीडायाः रूपकं यथा साधितं तत्र संरचना नैपुणी वर्तते। वैज्ञानिककविरयं वर्तते। प्रतिभापि अस्य प्रगल्भा वर्तते। नवोन्मेषं सर्वथा प्रकटीकरोति संस्कृतवाङ्मये अयं ऋषिराज जानीवर्यः। तेन राजनीतौ या क्रीडा भवति सा चतुरङ्गक्रीडारूपकेण सम्यक् अत्र निपुणतरं वर्णिता। प्रतीक्षाया कविता वर्तते इलाघोषवर्यायाः। सापि सरलया ललितगिरा कारुण्यतरङ्गिणीं प्रवाहयति। तथैव कौशलतिवारी वर्यस्य संस्कृतानुवादः अत्र प्रकाशितः रूसीमूलस्य
मुक्तेरन्वेषणम् इति शीर्षकेण कानिचित् काव्यानि अनुदितान्यपि सन्ति। केचन लेखाः अत्र विलसन्ति। सर्वम् अत्र पठनीयं वर्तते। ऋषिराजपाठकस्यापि होलीखेला इति काव्यं गीतं वा तस्य सङ्गीतनैपुणीं प्रमाणीकुरुते। काफी रागे त्रिताले च गीयते एतत् काव्यम्। एनम् अङ्कं परिपोषयन्ति संस्कृतजगद्वार्ता नवप्रकाशनचर्चा श्रद्धाञ्जलयः लेखकपरिचयः इति चत्वारः स्तम्भाः। हिन्दीभाषायामपि अरुणकुमारनिषादस्य समरक्षेत्रसमीक्षा पूर्वकं लेखः अत्र प्रकाशितः वर्तते। शुभ्रजीतसेनस्य कारोनाकम्पशतकसमीक्षा अत्र प्रकाशिता वर्तते। कल्पनादीक्षितवर्यायाः कारगिल काव्यम् आश्रित्य लेखः अत्र प्रकाशितः वर्तते। साकल्येन आधुनिकसंस्कृतसाहित्यस्य साम्प्रतिकसाहित्यस्य काश्चन सम्यक् गुम्फिताः समीक्षाः, कानिचित् रम्याणि काव्यानि, गद्यबन्धांश्च अयम् अङ्कः सञ्चिनुते। भूयो भूयो अभिनन्दनानि सन्तु सम्पादकवर्याणाम्। विशिष्य अत्र याः उल्लेखनीयाः रचनाः सन्ति तेषु तासु वा पलाशपुष्पं रीता त्रिवेदीवर्यायाः हृद्या कापि कविता वर्तते। नवीनं तत्त्वं तत्र विलसति। अन्यच्च हर्षदेवमाधवः सुरसरस्वत्याः साक्षात् हर्षस्वरूपः वर्तते। स्त्रीजातिपीडितानां संवेदनानि इति शीर्षकेण रचना एतस्य प्रकाशिता वर्तते। तस्याः काश्चन अंशान् पठित्वा स्वागतं कुर्वाणः सुरसरस्वत्याः सेवायाः अस्य समुद्यमस्य अहं वक्तव्यं स्वकीयमिमं समापयिष्यामि। प्रस्तूयते हर्षदेवमाधवस्य स्त्रीजातिपीडितानां संवेदनानि। हर्षदेवमाधवः सर्वत्र नवीनां सरणिं स्वकीयासु रचनासु आविष्कुरुते। नवान् विषयान् उपादत्ते, स्वीकुरुते वा नवीनान् पन्थान् आविष्कुरुते। अत्र काचन सर्वथा प्रायशः साहित्ये अस्पृष्टा एतावता समस्या उत्थापिता। प्रायशः अस्माकं विमर्शे अस्माकं विचारसरण्यां नारीं प्रति कारुण्यभावः दाक्षिण्यभावश्च पुरुषसमाजेन रक्ष्यते। किन्तु आधुनिकी या नारी वर्तते सा इदानीं तथा अबला नास्ति। सापि प्रबलायते। क्वचित् क्वचिच्च प्रबलानां महिलानां यादृशं कार्मण्यं तेन पुरुषाः त्रस्ताः अपि भवन्ति। यद्यपि एतादृशाः प्रसङ्गाः वा एतादृशी स्थितिर्वा बहुधा नैव विलोक्यते। अपवादस्वरूपमेव क्वचित् क्वचित् एतादृशाः प्रसङ्गाः अस्माभिः श्रूयन्ते। किन्तु पुरुषाः अपि प्रताडिताः भवन्ति पत्नीभिः महिलाभिर्वा इति। इदानीम् एषा स्थितिः विजृम्भमाणा क्वचित् क्वचित् दरीदृश्यते आधुनिके समाजे। हर्षदेवमाधवेन सा स्थितिः परामृष्टा काव्यद्वारेण। केचन अंशाः एव मया एतस्य काव्यस्य प्रस्तूयन्ते। नार्याः अपरैव काचन छविः अत्र तेन अंकिता निरूपिता वा।
तस्याः कण्ठे मङ्गलसूत्रमस्त्यहङ्कारस्य, तस्याः भाले कुङ्कुमचन्द्रकोऽस्ति क्रोधस्य, तस्याः नेत्रयोरस्ति कज्जलं कलहश्यामहृदयस्य, तस्याः भूषणानि सन्ति कटुवचनानि, तस्याः सौन्दर्यमस्ति अभिमानविषसिक्तं, सा या कापि भवेत्, तस्याः समीपे नास्ति स्नेहः प्रणयः कमपि कृतार्थं कर्तुं, तस्याः अस्तित्वमपि शुष्कनदी पर्यायः। एवमेव बहवः बन्धाः अत्र विलसन्ति, नार्याः दारुणैव कापि छविः त्रासजनकमेव रूपम् अत्र चित्रितं वर्तते। याः महिला कवयः सन्ति, स्त्री रचनाकाराः रचनाकर्त्र्यो वा सन्ति, तेषामपि तासामपि पक्षः अस्मिन् अङ्के समावेशितः खलु वर्तते। यतोहि इलाघोषवर्या अत्यन्तमेव सुचिन्तिततया स्त्रीजातेः वेदनां करुणां सम्प्रति या वर्तते तस्याः अपि स्वरूपं निर्दिशति। दिङ्मात्रमेव केवलम् अर्वाचीनसंस्कृतपत्रिकायाः नवीनः यः अङ्कः समुपलब्धः, तस्य सङ्केतो मया विधायि एतावदेव उक्त्वा विरमामि। सर्वेभ्यो धन्यवादाः। नमो नमः।